दशमस्कन्धः उत्तरार्धः अतः 50तमोऽध्यायः 50th chapter from shloka 1. श्रीशुक उवाच। प्राप्तिश्च कंसस्य महिष्यौ भरतर्षभ। अस्ति प्राप्तिश्च कंसस्य महिष्यो भरतर्षभ। अस्ति प्राप्तिश्च कंसस्य महिष्यो भरतर्षभ। भर्तरि दुःखार्थे ईयतुस्तत्पितुर्गृहान्। मृते भर्तरि दुःखार्थे ईयतस्म पितुर्गृहान्। मृते भर्तरि दुःखार्थे ईयतस्म पितुर्गृहान्। श्रीशुक उवाच। अस्ति प्राप्तिश्च कंसस्य महिष्यो भरतर्षभ। मृते भर्तरि दुःखार्थे ईयतस्म पितुर्गृहान्। मगधराजाय जरासन्धाय दुःखिते। पित्रे मगधराजाय जरासन्धाय दुःखिते। पित्रे मगधराजाय जरासन्धाय दुःखिते। योगया च क्रतुः सर्वं मातवैधव्यकारणम्। वेदया चक्रतः सर्वमात्मवैधव्यकारणम्। वेदया चक्रतः सर्वमात्मवैधव्यकारणम्। पित्रे मगधराजाय जरासन्धाय दुःखिते। वेदया चक्रतः सर्वमात्मवैधव्यकारणम्। अप्रियमाकर्ण्य शोकामर्षयुतो नृप। सदप्रियमाकर्ण्य शोकामर्षयुतो नृप। सदप्रियमाकर्ण्य शोकामर्षयुतो नृप। यादवी महीं कर्तुं चक्रे परममुद्यमम्। अयादवी महीं कर्तुं चक्रे परममुद्यमम्। अयादवी महीं कर्तुं चक्रे परममुद्यमम्। सदप्रियमाकर्ण्य शोकामर्षयुतो नृप। अयादवी महीं कर्तुं चक्रे परममुद्यमम्। सौहिणीभिः विंशत्या त्रिसृभिश्चापि संवृतः। अक्षौहिणीभिर्विंशत्या तिसृभिश्चापि संवृतः। अक्षौहिणीभिर्विंशत्या तिसृभिश्चापि संवृतः। राजधानी मथुरां न्यरुणत् सर्वतो दिशम्। यदुराजधानी मथुरां न्यरुणत् सर्वदोषिणम्। यदुराजधानी मथुरां न्यरुणत् सर्वदोषिणम्। अक्षौहिणीभिर्विंशत्या तिसृभिश्चापि संवृतः। यदुराजधानी मथुरां न्यरुणत् सर्वदोषिणम्। निरीक्ष्य तद्बलं कृष्ण उद्वेलमिव सागरम्। निरीक्ष्य तद्बलं कृष्ण उद्वेलमिव सागरम्। निरीक्ष्य तद्बलं कृष्ण उद्वेलमिव सागरम्। पुरं तेन समृद्धं स्वजनं च भयाकुलम्। स्वपुरं तेन समृद्धं स्वजनं च भयाकुलम्। स्वपुरं तेन समृद्धं स्वजनं च भयाकुलम्। निरीक्ष्य तद्बलं कृष्ण उद्वेलमिव सागरम्। स्वपुरं तेन समृद्धं स्वजनं च भयाकुलम्। चिन्तयामास भगवान् हरिः कारणमानुषः। चिन्तयामास भगवान् हरिः कारणमानुषः। चिन्तयामास भगवान् हरिः कारणमानुषः। तद्देशकालानुगुणं स्वावतारः प्रयोजनम्। तद्देशकालानुगुणं स्वावतारप्रयोजनम्। तद्देशकालानुगुणं स्वावतारप्रयोजनम्। चिन्तयामास भगवान् हरिः कारणमानुषः। तद्देशकालानुगुणं स्वावतारप्रयोजनम्। हनिष्यामि बलं ह्येतत् भुवि भारं समाहितम्। हनिष्यामि बलं ह्येतत् भुवि भारं समाहितम्। हनिष्यामि बलं ह्येतत् भुवि भारं समाहितम्। मागधेन समानीतं वश्यानां सर्वभूभुजाम्। मागधेन समानीतं वश्यानां सर्वभूभुजा। मागधेन समानीतं वश्यानां सर्वभूभुजा। हनिष्यामि बलं ह्येतत् भुवि भारं समाहितम्। मागधेन समानीतं वश्यानां सर्वभूभुजा। रक्षौहिणीभिः सङ्ख्यातं बट अश्वरथ कुञ्जरैः। रक्षौहिणीभिः सङ्ख्यातं बट अश्वरथ कुञ्जरैः। अक्षौहिणीभिः। वाहिनीभिः सङ्ख्यानम् भटअश्वरथकुञ्जरैः। मागधस्तु न हन्तव्यो भूयः कर्ता बलोद्यमम्। मागधस्तु न हन्तव्यो भूयः कर्ता बलोद्यमम्। मागधस्तु न हन्तव्यो भूयः कर्ता बलोद्यमम्। अक्षोहिणीभिः सङ्ख्यातम् भटअश्वरथकुञ्जरैः। मागधस्तु न हन्तव्यो भूयः कर्ता बलोद्यमम्। एतदर्थोऽवतारोऽयं भूभारहरणाय मे। एतदर्थोऽवतारोऽयं भूभारहरणाय मे। एतदर्थोऽवतारोऽयं भूभारहरणाय मे। संरक्षणाय साधूनां कृतोऽन्येषां वधाय च। संरक्षणाय साधूनां कृतोऽन्येषां वधाय च। संरक्षणाय साधूनां कृतोऽन्येषां वधाय च। एतदर्थोऽवतारोऽयं भूभारहरणाय मे। संरक्षणाय साधूनां कृतोऽन्येषां वधाय च। पुण्योऽपि धर्मरक्षायै देहः सम्भ्रियते मया। अन्योऽपि धर्मरक्षायै देहः सम्भ्रियते मया। अन्योऽपि धर्मरक्षायै देहः सम्भ्रियते मया। मायापि अधर्मस्य काले प्रभवतः क्वचित्। निरामायापि अधर्मस्य काले प्रभवतः क्वचित्। निरामायापि अधर्मस्य काले प्रभवतः क्वचित्। अन्योऽपि धर्मरक्षायै देहः सम्भ्रियते मया। निरामायापि अधर्मस्य काले प्रभवतः क्वचित्। एवं ध्यायति गोविन्द आकाशात् सूर्यवर्चसौ। एवं ध्यायति गोविन्द आकाशात् सूर्यवर्चसौ। एवं ध्यायति गोविन्द आकाशात् सूर्यवर्चसौ। ऋतौ उपस्थितौ सद्यः ससूतौ सपरिच्छदौ। उपस्थितौ सद्यः ससूतौ सपरिच्छदौ। रथौ उपस्थितौ सद्यः ससूतौ सपरिच्छदौ। एवं ध्यायति गोविन्द आकाशात् सूर्यवर्चसौ। रथौ उपस्थितौ सद्यः ससूतौ सपरिच्छदौ। आयुधानि च दिव्यानि पुराणानि यदृच्छया। आयुधानि च दिव्यानि पुराणानि यदृच्छया। आयुधानि च दिव्यानि पुराणानि यदृच्छया। दृष्ट्वा तानि हृषीकेशः सङ्कर्षणमथाब्रवीत्। दृष्ट्वा तानि हृषीकेशः सङ्कर्षणमथाब्रवीत्। दृष्ट्वा तानि हृषीकेशः सङ्कर्षणमथाब्रवीत्। आयुधानि च दिव्यानि पुराणानि यदृच्छया। दृष्ट्वा तानि हृषीकेशः सङ्कर्षणमथाब्रवीत्। पश्यार्यव्यसनं प्राप्तं यदूनां तु अवतां प्रभो। पश्यार्यव्यसनं प्राप्तं यदूनां तु अवतां प्रभो। पश्यार्यव्यसनं प्राप्तं यदूनां तु अवतां प्रभो। एष ते रथ आयातो दयितानि आयुधानि च। एष ते रथ आयातो दयितानि आयुधानि च। एष ते रथ आयातो दयितानि आयुधानि च। पश्यार्यव्यसनं प्राप्तं यदूनां तु अवतां प्रभो। एष ते रथ आयातो दयितानि आयुधानि च। यानम् आस्ताय जह्येतद्व्यसनात् स्वान् समुद्धर। यानमास्ताय जह्येतद्व्यसनात् स्वान् समुद्धर। यानमास्ताय जह्येतद्व्यसनात् स्वान् समुद्धर। संहिनौ जन्म साधूनाम् ईश शर्मकृत्। एतदर्थं हिनौ जन्म साधूनामीश शर्मकृत्। एतदर्थं हिनौ जन्म साधूनामीश शर्मकृत्। यानमास्थाय जह्येतद्व्यसनात् स्वान् समुद्धर। एतदर्थं हिनौ जन्म साधूनामीश शर्मकृत्। त्रयोविंशत्यनीकाख्यं भूमेर्भारम् अपाकुरु। त्रयोविंशत्यनीकाख्यं भूमेर्भारमपाकुरु। त्रयोविंशत्यनीकाख्यं भूमेर्भारमपाकुरु। एवं सम्मन्त्य दाशार्हौ दंशितौ रतिनौ पुरात्। एवं सम्मन्त्य दाशार्हौ दंशितौ रतिनौ पुरात्। एवं सम्मन्त्य दाशार्हौ दंशितौ रतिनौ पुरात्। त्रयोविंशत्यनीकाख्यं भूमेर्भारमपाकुरु। एवं सम्मन्त्य। मन्त्र्यदाशारौ संस्थितो रथिनो पुरात्। जगद्वधुः स्वायुधाढ्यौ बलेन अल्पीयसा वृतौ। जग्मतुः स्वायुधाढ्यो बलेन अल्पीयसा वृतौ। जग्मतुः स्वायुधाढ्यो बलेन अल्पीयसा वृतौ। दत्नो विनिर्गत्य हरिः दारुकसारथिः। शङ्खं दद्मौ विनिर्गत्य हरिर्दारुकसारथिः। शङ्खं दद्मौ विनिर्गत्य हरिर्दारुकसारथिः। जग्मतुः स्वायुधाढ्यो बलेन अल्पीयसा वृतौ। शङ्खं दद्मौ विनिर्गत्य हरिर्दारुकसारथिः। परसैन्यानं हृदि वित्रासवे पतुः। परसैन्यानां हृदि वित्रासवे पथुः। परसैन्यानां हृदि वित्रासवे पथुः। आवाहमागतो वीक्ष्य हे कृष्णपुरुषाधम। आवाहमागतो वीक्ष्य हे कृष्णपुरुषाधम। आवाहमागतो वीक्ष्य हे कृष्णपुरुषाधम। ततो भूत्परसैन्यानां हृदि वित्रासवे पथुः। तावाहमागतो वीक्ष्य हे कृष्णपुरुषाधम। त्वया योद्धुमिच्छामि बलेनैकेन लज्जया। त्वया योद्धुमिच्छामि बलेनैकेन लज्जया। त्वया योद्धुमिच्छामि बलेनैकेन लज्जया। तेन हि त्वया मन्द न योत्स्य याहि बन्धुहन्। उक्तेन हि त्वया मन्द न योत्स्ये याहि बन्धुहन्। उक्तेन हि त्वया मन्द न योत्स्ये याहि बन्धुहन्। न त्वया योद्धुमिच्छामि बलेनैकेन लज्जया। उक्तेन हि त्वया मन्द न योत्स्ये याहि बन्धुहन्। राम यदि श्रद्धा युध्यस्व धैर्यमुद्वह। राम यदि श्रद्धा युध्यस्व धैर्यमुद्वह। तव राम यदि श्रद्धा युध्यस्व धैर्यमुद्वह। वामक्षरैश्चिह्नं देहं स्वर्याहि मां जहि। हित्वा वामक्षरैश्चिह्नं देहं स्वर्याहि मां जहि। हित्वा वामक्षरैश्चिह्नं देहं स्वर्याहि मां जहि। तव राम यदि श्रद्धा युध्यस्व धैर्यमुद्वह। हित्वा वामक्षरैश्चिह्नं देहं स्वर्याहि मां जहि। भगवानुवाच। श्रीभगवानुवाच। श्रीभगवानुवाच। शूराविकथन्ते दर्शयन्त्येव पौरुषम्। शूराविकथन्ते दर्शयन्त्येव पौरुषम्। शूराविकथन्ते दर्शयन्त्येव पौरुषम्। भीमो वचो राजन्नातुरस्य मुमूर्षतः। भीमो वचो राजन्नातुरस्य मुमूर्षतः। भीमो वचो राजन्नातुरस्य मुमूर्षतः। श्रीभगवानुवाच। न शूराविकथन्ते दर्शयन्त्येव पौरुषम्। भीमो वचो राजन्नातुरस्य मुमूर्षतः। श्री हरये नमः। श्री हरये नमः। जीवनस्मरणं गोविन्द गोविन्द।